मङ्गलं कौसलेन्द्राय महनीयगुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं विश्वामित्रान्तरङ्गाय मिथिलानगरीपते भाग्यानां परिपाकाय भव्यरूपाय मङ्गलं पितृभक्ताय सततं भ्रातृभिः सह सीतया वन्दिताखिललोकाय रामभद्राय मङ्गलं त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मङ्गलं सौमित्रिणा च जानक्य चापबाणासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलं दण्डकारण्यवासाय खण्डितामरशत्रवे गृध्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलं सादरं शबरीदत्त फलमूलाभिलाषिणे सौलभ्यपरिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलं हनुमत्समवेताय हरीशाभीष्टदायिने वालिप्रमथनायास्तु महाधीराय मङ्गलं श्रीमते रघुवीराय सेतुल्लङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलं विभीषणकृते प्रीत्या लङ्काभीष्टप्रदायिने सर्वलोकशरण्याय श्रीराघवाय मङ्गलम् आसाद्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलं भद्राचलनिवासाय भद्राय परमात्मने जानकी प्राणनाथाय रामचन्द्राय मङ्गलं श्रीसौम्यजामातृमुने कृपयास्मासु शेयुषे महते मम नाथाय रघुनाथाय मङ्गलं मङ्गलाशासनपरैर्मदाचार्यपुरोगमये सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलं रम्यजामातृमुनिना मङ्गलाशासनं कृतं त्रैलोक्याधिपतिः शमान् करोतु मङ्गलं सदा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।